अथ रत्नसामान्यपद्धतिः। उदर्चिषस्ते रङ्गेन्द्रपादावनिबहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्। उदर्चिषस्ते रङ्गेन्द्रपादावनिबहिर्मणीन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्। विदेहि शौरेर्मणिपादुके त्वं विपद्यमाने मयि रश्मिजालैः आसीदतामन्तककिङ्कराणां वित्रासनान् वेत्रलता विशेषान्। मुकुन्दपादावनिमध्यनाड्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकादवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति। असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति। अमोघवृत्तेर्मणिपादरक्षे मुरद्विषो मूर्तिमती दया त्वम्। रङ्गेशपादावनितावकानां रत्नोपलानां द्युतयः स्फुरन्ति। श्रेयः फलानां श्रुतिवल्लरीणाम् उपग्नशाखा इव निर्व्यपायाः। कस्यापि पुंसः कनकापगायाः पुण्ये सलीलं पुलिनेशयालोः। समीपवृत्तेर्मणिपादुके त्वं संवाहयन्तीव पदं करैः स्वैः। दिदृक्षमाणस्य परं निधानं स्नेहान्विते योगदशाविशेषे। संवित्प्रदीपं मणिपादरक्षे सन्धुक्षयन्तीव मरीचयस्ते। समाधिबाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्तिः। स्थानं प्रयातों तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या। बध्नासि रङ्गेश्वरपादरक्षे मन्ये यथार्हं मणिरश्मिजालैः। सेवानतानां त्रिदशेश्वराणां शेषापटीं शेखरसन्निकृष्टाम् भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्थान्। उदर्चिषश्चिन्तयतां जनानां चिन्तामणि त्वं मणयस्त्वदीयाः। नाथस्य दत्ते नदराजकन्या पातुं शुभान् पादनखेन्दुरश्मीन्। मणिप्रभाभिः प्रतिपन्नपक्षां लीलाचकोरीमिव पादुके त्वाम्। जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात्। आकृष्य दूरान् मणिरश्मिजालैः अनन्यलक्ष्यानि विलोचनानि। रङ्गेशपादावनितावकीनैः स्पृष्टा कदाचिन्मणिरश्मिपाशैः। कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कषाभिघातम्। रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितान्यप्रतिगैर्मयूखैः। आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोललक्ष्मीं। निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविधं प्रतिपद्यमाना। शय्याफणीन्द्रमभितो भवती विधत्ते रत्नांशुभिर्यवनिकामिव दर्शनीयाम्। सद्यस्त्वदुद्ग्रहदशां नमिताकृतीनां स्रस्तां शुकं निजरुचा मणिपादुके त्वं। पद्मासहाय परिवार विलासिनीनां पट्टां शुकैरिव पयोधरमावृणोषि। देवस्य रङ्गवसते पुरतः प्रवृत्तैः उद्धूत विश्वतिमिरान् मणिरश्मिजालैः। मन्ये मदीय हृदयायतन प्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम्। आकीर्णरत्ननिकरां मणिपादुके त्वां रङ्गेश्वरस्य ललितां विपणिं प्रतीमः। यत्संश्रयेण भवति स्थिरभक्तिमूल्यं कैवल्यमत्र जगतां क्रयविक्रयार्हम्। व्यङ्क्तुं क्षमं भगवतो जगदीश्वरत्वं वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम्। आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीदनाभरणसुन्दरमङ्घ्रिपद्मम्। रत्नप्रभापटलचक्रमनोहरा त्वं पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः। मन्ये तदेतदुभयं मणिपादरक्षे चक्राब्जमण्डलमकिञ्चन रक्षणार्थम्।
त्रासात् स्वयं प्रणमतां धनुजेश्वराणां सङ्ख्येवलो न शिरसामपि मौलिरत्नैः आयोजयत्यनुकलं मणिपादुके त्वां सैरन्ध्रिकेव मुरवैरिकृपाणधारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितान्यसुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनां पादावणिप्रणयिनां प्रतिपादितार्थां क्रीडासरोजमिव शौरिपदं वहन्तीं प्रत्युक्तरत्ननिकरप्रतिपन्नशोभां पश्यामि रोहणगिरेरधिदेवतां त्वां यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विदत्ते शक्रादिदैवतशिखामणिराज्यमानैः तामेव ते प्रकटयन्ति पदैरभिज्ञां रत्नाङ्गुरैरविरला मणिपादरक्षे पाकोन्मुखैः परिगता पुरुषार्थसस्यैः देवेन रङ्गपतिना जगतां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वं निर्धूतमोहतिमिरास्तव रत्नदीपैः निर्विश्यमानविभवं नदराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थं पादावणि त्वयि निवेशितभावबन्धाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावनितावकीनः आर्द्रापराधपरिकिन्न धियां प्रजानाम् आश्वासनार्थ इव भाति करप्रसारः व्यामोह्यतो विषयिबालमृगान्मदीयान् संसारगर्मजनितासु मरीचिकासु पादावणि प्रगुणरत्नमयूखजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्षयमानाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रां नीवीमवैमि भवतीं निगमान्तवाचां रामस्य रङ्गवसतेश्चरणानुषङ्गात् काष्ठाङ्गतां भुवनपावनतां दधाना पादावणि प्रचुररत्नशिला निबद्धा संसारसन्तरणसेतुरसि प्रजानां दिविषन्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिवि रङ्गपतेर्महोत्सवार्थं वितता वन्दनमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसामिव हन्तलोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनाथे रहसि त्वं सविधे निविश्य लक्ष्म्याः परिपुष्यसि रत्नधामभिस्वैः अनसूयेव मनोज्ञमङ्गरागं तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरमंशुकं मनोज्ञं जरदं शुकवत् सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यं निजरत्नकराञ्चलैर्मदीयान् अपराधानवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं माम् रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणि वागुरेव वितता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नवाम् अधिशयितफणेश्वरस्य शौरेः स्वयमधिरूढपदोपधानपार्श्वा मणिवलयजुषा करेण मन्दं स्पृशसि पदावनि पादयोर्युगं तत् भवत्यन्ते त्वां प्रणतस्य जन्तोः तदोकोग्रज्वलनं त्वत्प्रकाशैः यतो नाड्या मध्यमया विनिर्यन्
गतिं विन्देत् केशवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरधिगमतमं नः पारमारोपयन्ति कमलनयनमाद्यं कर्णधारं दधाना भवसि भवपयोदेः पादुके पोतपात्री मणिगणकिरणैस्ते कल्पिते गुल्मभेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्यां हरति चरणरक्षे भक्तिपाशावरुद्धं हृदयहरिणयूतं प्राणिनां रङ्गनाथः परिचितपदमूला पादुके रङ्गिणस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तथापि भवति वृषमधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनां कल्पश्रेणी दिनपरिणतौ जन्तुजाले प्रसुप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैर्वासगेह प्रदीपाः सम्पद्यन्ते सह कमलया जागरूकस्य यूनः श्रीरङ्गेन्दोश्चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयि मखभुजामानतान् मौलिभागान् तेषां चूडामणिभिरनगैस्तावकानां मणीनां केशाकेशि प्रभवति मितस्त्रासलेशोज्जितानां त्वद्रत्नोपलरश्मिपञ्जरतनोत्राणं स्थिरं बिभ्रतो मातर्माधव पादुके न तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोत्सिक्तदुराड्यजिह्मकबिलद्वापालकोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्धचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनी प्रस्तौषी प्रतियत्नरत्ननिकर ज्योतिश्चटामुद्भटां तन्मन्ये त्वदनन्यसूरिपरिषन्मध्ये निवेशाय नः तादृग्वासरसेऽपि भेतुमचिरादस्माकमन्धन्तमः सलीलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशा सौधानष्टौ जनयसि तदा निर्भरमिलन् मणिच्छाया माया घनघटितकेतु व्यतिकरान् महार्घैराश्लिष्टां मणिभिरवधूतद्युमणिभिः कथञ्चित् क्षेत्रज्ञैरधिगतपदामम्ब भवतीं मुकुन्देन त्रातुं पदकमलमूले विनिहितां निराबाधां मन्ये निधिमणघवाचां निरवधिं तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कं तेजस्त्रितयमिदं ते शङ्के रङ्गेन्द्रपादुके तेजः तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्कम् तेजस्त्रितयमिदं ते शङ्के रङ्गेन्द्रपादुके तेजः इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे रत्नसामान्यपद्धतिः पञ्चदशी।